नमः प्रदनाय चोत्तरनाय च नमः आचार्याय च लाद्याय च नमः शिष्याय च भेद्याय च नमः जगत्याय च वाक्याय च षट्तारकानावाहयामि स्थापयामि बोधयामि षट्तारकदेवताभ्यो नमः लम्प्रतिपत्पात्ने गन्धं प्रकल्पयामि अम्मात्पात्ने कल्पयामि मात्पात्ने कल्पयामि रमदेशत्वदीपं प्रकल्पयामि कुमरत्तात्ने रम्भाफलानि निवेदयामि सन्दरत्तात्ने ताम्बूल सर्वजरान् परिकल्पयामि अभीष्टसिद्धिं मे देहि शरणागतवत्सल भक्त्या समर्पयेद्भ्यम् अष्टमावरणार्चनम् अष्टमावरणार्चनम् भगवान् सर्वात्मफलं परमेश्वरार्पणमस्तु समन्वये परेशाना समन्वये परेशा जपल समन्वये परेशान परामृत रसप्रिया अनुज्ञां देहि मे शंभो नवमा आवरणार्चने नवमावर्णस्य वेदादक्षिणापदमावाहनं करिष्ये सदधस्पदेमद्भुतं प्रेमेन्द्रस्य काम्यं सनिं मेधामयाशिषमो वेदादक्षिणावर्ते ओं नमः शिवाय वेदादक्षिणावर्तमावाहयामि स्थापयामि बोधयामि लम्बुयत्न गन्धं प्रकल्पयामि हम आकाश पुष्पं प्रकल्पयामि यं वासि धूपं प्रकल्पयामि तं देशस्य दीपं प्रकल्पयामि अमृतत्वात्मे रम्भाफलानि वेदं सन्दरत्वात्मे ताम्बूला सर्वजरान् परिकल्पयामि अभीष्टसिद्धिं मे देहि शरणागतवत्सल भक्त्या समर्पयेद्भ्यं नवमावरणार्चनं नवमावरणस्थिता एकलिङ्गात्व दक्षिणामूर्ति आवाय पूजा भगवान् फलं परमेश्वरार्पणमस्तु समृण्मये परेशाना ये परेशान परामृत रसप्रिया अनुज्ञां देहि मे शंभो दशमा आवरणार्चने दशमावरणस्थित पंचात्रिंशत्लिंगात्मक महात्रिपुरसुन्दर्यावाहनं करिष्ये ओं देवीं वाजमनेन्द्र देवास्तां विश्वरूपा पशुवन्दे सानमन्द्रे शमोर्जन्तुहाना धेतुर्भागस्मात् पदुष्टुलेदो दुर्गा महात्रिपुरसुन्दर्यावाहयामि स्थापयामि बोधयामि लम्बुदत्पात्ने गन्धं प्रकल्पयामि हम आकाशं पुष्पं प्रकल्पयामि यं वासि धूपं प्रकल्पयामि तं देशदीपं प्रकल्पयामि अमृतत्वात्मे अमृतनैवेद्यं प्रकल्पयामि सुन्दरत्वात्मे ताम्बूला सर्वजरान् परिकल्पयामि अभीष्टसिद्धिं मे देहि शरणागतवत्सल भक्त्या समर्पयेद्भ्यं दशमावरणस्थिता एकादश दशमावरणस्थिता महात्रिपुरसुन्दरी आवाज पूजा भगवान् सर्वात्मफलं परमेश्वरार्पणमस्तु चपणि समन्वये परेशान परामृत रसप्रिया अनुज्ञां देहि मे शंभो एकादश आवरणार्चने पंचाविंशतिलिंगात्मका महालिंगपदेवतावाहनं करिष्ये ओं त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनो उर्वारुकमेवन्दना मृत्योर्मुक्षयमामृतात् महालिंगपदेवतावाहयामि स्थापयामि पूजयामि लम्बुयत्न गन्धं प्रकल्पयामि हम आकाशं पुष्पं प्रकल्पयामि यं वासि धूपं प्रकल्पयामि रं देशत्वात्मे दीपं प्रकल्पयामि रम्भाफलानि वेदं सन्दरत्वात्मे ताम्बूला सर्वजरान् परिकल्पयामि अभीष्टसिद्धिं मे देहि शरणागतवत्सल भक्त्या समर्पयेद्भ्यं एकादशावरणार्चनम् परमेश्वरार्पणमस्तु ఇక్కడతో ఆవరణార్చన అయిపోయిందండి. ఇప్పుడు ఏంటంటే ఈ పూజ సాధుకునే దేవతలు అన్నమాట వీళ్ళు. ఇప్పుడు వీళ్ళకి చేస్తాము. ఈ యొక్క చెప్పాను ఇందాక నందీశ్వర వృషధ్వజ చిత్రగుప్త యమ బహిష్చండికేశ్వర ఈ ఆరుగురు కూడా పూజా సాధుకునే దేవతలు. ఓం వృషధ్వజమావాహయామి ఓం नमः शिवाय नंदीश्वरपरिशमावाहयामि ओम नमः शिवाय चित्रमावाहयामि ह्रीं नमः शिवाय चित्रगुप्तमहापरिशमावाहयामि ह्रीं ओम नमः शिवाय यमाय परिशमावाहयामि ओम नमः शिवाय వైశ్చండీశ్వర పరశమావాహయామి స్థాపయామి పూజయామి. వీరికి నైవేద్యం ఏంటయ్యా అంటే ఇదిగోండి ఈ అక్షతలతోనే అర్చన చేయాలన్నమాట. అంటే స్వామివారికి అర్చన చేసిన అక్షతలతో చేయాలి. తర్వాత ఇదే నైవేద్యం పెట్టేసాను. लम्बुयत्न गन्धं प्रकल्पयामि हम आकाशं पुष्पं प्रकल्पयामि यं वासि धूपं प्रकल्पयामि तं देशदीपं प्रकल्पयामि अमृतत्वात्मे कलीफलानि निवेदयामि सुन्दरत्वात्मे ताम्बूला सर्वजरान् परिकल्पयामि अभीष्टसिद्धिं मे देहि शरणागतवत्सल भक्त्या समर्पयेद्भ्यं
భక్త్యా సమర్పిత ఏతుభ్యం అక్కర్లేదు వాడికి అక్కర్లేదు